श्री गुरु सच्चिदानंद शिवाभिनवपूर्वकः नृसिंह भारती स्वामी श्रेयसे भूयसेस्तु नः। श्रीमच्छंकर भगवत्पादाचार्यैः शृंगगिरौ प्रतिष्ठापिते शारदापीठे सुरेश्वराचार्य प्रभृति समागतायाम् अविच्छिन्न परंपरायां त्रयस्त्रिंशत्तमाः अधिपतयः जगद्गुरु श्री सच्चिदानंद शिवाभिनव नृसिंह भारती महास्वामिनः ते भगवत्पादानाम् अवतारभूताः इत्येव प्रसिद्धाः। भगवत्पादानां तेषांच जीविते बहु साम्यं दृश्यते इति तादृशी प्रथा समायासीत्। इतः सार्धशतवर्षेभ्यः प्राक् महीशूरनगर्यां शतकोटिरामशास्त्रिणः इति कुणिगल् रामशास्त्रिणः इत्यपि प्रथिताः पंडितसार्वभौमाः आसन्। तेषां पुत्रत्वेन एते अस्मत्परमेष्ठिगुरुचरणाः आविर्भूवन् तेषां बाल्ये शिवस्वामीति नाम आसीत्। शंकराचार्या इव एतेपि बाल्ये एव पित्रा व्ययुज्यन्त। भ्रात्रा उपनायिताः वेदे संस्कृते च बाल्ये एव विशिष्टं प्रवेशम् अलप्सत। य उषता मनसा सोममस्मै सर्वहृदा देवकामः सुनोति। शृंगगिरि शारदा पीठाधीश्वराणां जगद्गुरु श्री नृसिंह भारती स्वामिनां दर्शनेन ते आत्मानं धन्यमन्वत। ते वृद्धश्रीचरणाः अष्टवर्षवयस्काय शिवस्वामिने सन्यासाश्रमं प्रदाय सच्चिदानंद शिवाभिनव नृसिंह भारतीति योगपट्टं प्रादुः। त एव शिष्यस्वामिभ्यः वेदान्ततत्त्वम् उपादिक्षन् एवं न्यायादिशास्त्रेष्वपि विनीतम् अकारयन् गुरुभिः सह 12 वर्षाणि यात्रां विधाय एते स्वामिनः
शृङ्गगिरिं समायासिषुः गुरूणां विदेहकैवल्योत्तरं शृङ्गगिरि शारदा पीठाधिपत्यं स्वीकृत्य द्वित्रवारं देशसञ्चारं विधाय लोकान् सनातनधर्मस्य तत्त्वम् अवबोध्य बहुधा लोकानुग्रहम् अकार्षुः. On returning to Sringeri after his tours, the Mahaswamiji spent several years in seclusion at Sringeri and engaged in severe penance. He began taking a personal interest in imparting the Upanishadic teaching of Brahmavidya, the knowledge of the self. Some of the Mahaswamiji's illustrious disciples include Sri Virupaksha Shastri, who taught Vedanta to Jagadguru Sri Chandrasekhara Bharati Mahaswamiji, and Sri Venkataraman, who became the Shankaracharya of the Puri Pitham as Sri Bharati Krishna Tirtha. During his Vijay Yatras, the Mahaswamiji observed the lack of reverence and gratitude towards Sri Shankaracharya. A profound thought began slowly maturing in the Mahaswamiji's mind. Why not build a shrine at the birthplace of Sri Shankaracharya? Unlike Ayodhya and Mathura, the birthplaces of Lord Rama and Lord Krishna, there was no birthplace to identify with the divinity of Sri Shankaracharya. He felt that a memorial at his birthplace could re-establish a cultural link to Sri Shankaracharya among the masses. They could experience the presence of this great saint philosopher as they walked the sands that he walked as a child. It would serve as an anchor and belief in the life and teachings of Sri Shankaracharya. तेषां मनसि काचित् भावना समुदभूत्. ये अस्य सनातनधर्मस्य समुद्धारकाः, यैश्च अस्य वेदान्तशास्त्रस्य प्रचारो व्यधायि, ये च चतुराम्नाय पीठानि प्रतिष्ठाप्य सनातनधर्मस्य सार्वधिकप्रचाराय व्यवस्थां विदधिरे, तेषां शङ्कराचार्याणां स्मृतिः सर्वदा लोकानां स्यात् इति. करोमि कायेन तव अङ्घ्रिसेवां, ब्रवीमि वाचा तव पुण्यनाम. करोमि कायेन तव अङ्घ्रिसेवां, ब्रवीमि वाचा तव पुण्यनाम. ध्यायामि मूर्तिं तव हृत्सरोजे, ध्यायामि मूर्तिं तव हृत्सरोजे. प्रसीद शीघ्रं यतिराजमह्यं, प्रसीद शीघ्रं यतिराजमह्यं. प्रसीद शीघ्रं यतिराजमह्यम्. तदर्थं शङ्कराचार्याणां जनिभूमिः कुत्र इति अन्वेषणम् आरप्सत. शङ्करदिग्विजये वर्तमानानि चिह्नानि मनसि कृत्य केरलेषु पूर्णानदीतीरे वर्तमानः कालटी नामको ग्राम एव
తేషాం జనిభూమిః ఇతి నిశ్చిత్య తత్ర తేషాం ఏవం శారదా పరమేశ్వర్యాశ్చ ద్వే మందిరే విశిష్టే నిరమాపయన్. తేషాం కాలటీక్షేత్రాన్వేషణే విశిష్టః సహకారः తిరువనంతపుర మహారాజేన మూలర్క్షజాతేన రామవర్మణ సమవాప్తః. The Mahaswamiji took a significant step in reminding the world about the Master's teachings by formally instituting the Shankara Jayanti festival to honor the birth of Sri Shankara. एवं यस्मिन् दिने शंकराचार्याणाम् आविर्भावः समुदभूत् तत् दिनं वैशाखशुक्लपञ्चमी सर्वेषाम् आस्तिकमतावलम्बिनां नितरां पूततमं दिनं तस्मिन् दिने शंकरजयन्त्युत्सवः प्रवर्तनीयः इत्यपि सर्वानपि लोकान् आजिज्ञवन्. As part of this 5-day celebration, Sri Shankaracharya was worshipped and his commentaries were recited. In the evenings, the Mahaswamiji crystallized the Master's teachings by giving simple and penetrating discourses. शंकराचार्यैः विरचिताः सर्वेपि ग्रन्थाः प्रकाशनीयाः इति संकल्प्य तदर्थं स्वप्रियं शिष्यं टीके बालसुब्रह्मण्यार्यं न्ययुञ्जत. स च महत्या भक्त्या तेषाम् आज्ञाम् अनुसृत्य शंकराचार्याणां सर्वानपि ग्रन्थान् शाङ्करग्रन्थावलीति नाम्ना मुद्राप्य तस्मिन्नेव माघशुक्लद्वादशी दिने तेषामेव सन्निधौ समार्पयत्. सनातनधर्मस्य आकरभूतानां वेदशास्त्राणां प्रचारोप्यावश्यकः इत्यभिसन्धायते शृङ्गगिरिक्षेत्रे सद्विद्या संजीवनी नाम्नीं पाठशालां प्रतिष्ठाप्य वेदशास्त्रयोः अभ्यासार्थं व्यवस्थां व्यधाशिषुः. एवं कल्याणनगरी इत्यभिधे बेङ्गलूरुपत्तने भारतीय गीर्वाण प्रौढविद्याभिवर्धिनी पाठशाला इत्यभिधया एकां शास्त्रपाठशालां प्रत्यस्थापयन् यस्यां पाठशालायां पूर्वोत्तरमीमांसे यथासम्प्रदायम् अध्यापयितुं व्यवस्था व्यधायि. तस्यां पाठशालायाम् अधीत्य पूर्वोत्तरमीमांसयोः विशिष्टं प्रावीण्यम् अधिगतवन्तः विपश्चिदपश्चिमाः बहवः आसन् ये भारते विशिष्टां ख्यातिम् अवाप्नुवन्. The Mahaswamiji also instituted an annual gathering of Vedic scholars and called it the Mahaganapati Vakyartha Vidvat Sabha. The Vidvat Sabha continues to the present day
and has played an important role in keeping our scholarly traditions alive. All these efforts of the Mahaswamiji revitalized the study of the Vedas and Vedanta. Jagadguru Sachidananda Shivabhinava Narasimha Bharati Mahaswamiji can be called the rejuvenator of Sanatana Dharma in modern times. Whatever we are seeing in Sringeri today owes its origin to this great Guru. It was he who conceived a new temple structure for Goddess Sharada. He had an idea to change the wooden structure into a granite structure which he had seen in Chettinadu style, and he conceived it, and it was he who started this work. It was again Jagadguru Sachidananda Shivabhi Narasimha Bharati Mahaswamiji who could foresee that in times to come, the number of people to visit Sringeri would go up every year. And it was he who, to continue his penance and solitude, he decided that he should move away from the mainland of Sringeri into a forest. And he chose the other side of the river and named it Narasimhavana. This name originates from his guru, Narasimha Bharati, and it was at this place he migrated himself and started continuing his penance and studies. This area has now got the name Narasimhavana, and the gurus in succession after Jagadguru Sachidananda Shivabhi Narasimha Bharati Mahaswamiji started to stay there, and even to this day we can see the adhishtanams of the 33rd, 34th and 35th gurus in the Narasimhavana. The Sachidananda Vilasa, which was started in Narasimhavana, has now grown and a new Guru Bhavana has come. All this I am mentioning only to highlight the forethought that this great Guru had in migrating himself to Narasimhavana and starting that beautiful forest atmosphere where the pontiffs can spend their time in solitude, studies and penance. तादृशाः महापुरुषाः श्री सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिनः येषां कृपया वयं सर्वेपि अधुना भगवत्पाद शंकराचार्याणां जनिभूमिं कालटीं जानीमः। वैशाखशुक्लपञ्चम्यां तेषां जयन्तीम् अनुतिष्ठामः। तेषां सर्वानपि ग्रन्थान् अवलोकयितुं शक्नुमश्च। तादृशाः महापुरुषाः सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिनः शृंगगिरि शारदा पीठं 33 वर्षाणि अलंकृत्य परिधावि वर्षे चैत्रशुक्लद्वितीयां तिरोबभूवुः। तेषां महापुरुषाणां स्मरणेन वयं सर्वेपि आत्मानं धन्यं कुर्याम, जनुषः साफल्यम् अवाप्नुयाम।